जय देव दत्ता अवधूता हो साई अवधूता। जोडून करतव चरणी ठेवी तो माथा। जय देव अवतरशी तो एका धर्माते ग्लानी। नास्तिका नाही तुला विषि निज भजनी। दाविसी नाना लीला असंख्य रूपानी। हर्षी दीनांचे तू संकट दिन रजनी। जय देव दत्ता अवधूता हो साई अवधूता। जोडून करतव चरणी ठेवी तो माथा। जय देव यवन स्वरूपी ऐक्या दर्शन त्वादिधले। संशय निरसुनिया तद्वैता घालविले। गोपी चंदा मंदा त्वाची उद्धरिले। मोमिन वंशी जन्मुनि लोका तारियले। जय देव दत्ता अवधूता हो साई अवधूता। जोडून करतव चरणी ठेवी तो माथा। जय देव वेदन तत्वी हिंदू यवनांचा काही। दाबायासी झाला पुनरपि नरदेही। पाहसी प्रेमाने तो हिंदू यवनाही। दाविसी आत्मत्वाने व्यापक हा साई। जय देव दत्ता अवधूता हो साई अवधूता। जोडून करतव चरणी ठेवी तो माथा। जय देव देवा साई नाथा त्वत्पदनत भावे। परमाया मोहित जनमोचन झनी भावे। त्वत्कृपया सकलांचे संकट निरसावे। देशील तरते त्वद्यश कृष्णाने गावे। जय देव दत्ता अवधूता हो साई अवधूता। जोडून करतव चरणी ठेवी तो माथा। जय देव शिर्डी माझे पंढरपूर साई बाबा रमावर। बाबा रमावर साई बाबा रमावर। शुद्ध भक्ती चंद्रभागा भाव पुंडलिक जागा। पुंडलिक जागा भाव पुंडलिक जागा। याहो अवघे जन करू बाबा शिवंदन। साई शिवंदन करू बाबा शिवंदन। गणू म्हणे बाबा साई धाव पाव माझे आई। पाव माझे आई धाव पाव माझे आई। घालीन लोटांगण वंदिन चरण डोळ्यान पाहिन रूप तुझे। प्रेमे अलंगिन आनंदे पूजिन भावे ओवाळिन म्हणे नामा। त्वमेव माता पिता त्वमेव त्वमेव बन्धु सखा त्वमेव। त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायति समर्पयामि। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरि। श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे। अनंता तुला ते कसे रे स्तवावे। अनंता तुला ते कसे रे नमावे। अनंता मुखाचा शिनेशेष गाता। नमस्कार साष्टांग श्री साईनाथा। स्मरावे मनी त्वत्पदा नित्य भावे। पुरावे तरी भक्तीसाठी स्वभावे। तरावे जगातारुणी मायताता। नमस्कार साष्टांग श्री साईनाथा। वसे जो सदा दावया संत लीला। दिसे अज्ञ लोकान् परिजो जनाला। परियंतरी ज्ञान कैवल्यदाता। नमस्कार साष्टांग श्री साईनाथा। वरालाधला जन्म हा मानवाचा। नरासार्थका साधनी भूत साचा। धरू साई प्रेमा गळाया अहंता। नमस्कार साष्टांग श्री साईनाथा। धरावे करीसान अल्पज्ञ बाला। करावे आम्हा धन्य चुंबो निगाला। मुखी घाल प्रेमे खरा ग्रास आता। नमस्कार साष्टांग श्री साईनाथा। सुरादिकजांच्या पदावंदिताती शुकादिकजांते समानत्व देती। प्रयागादितीर्थे पदी नम्र होता। नमस्कार साष्टांग श्री साईनाथा। तुझ्या ज्या पदा पाहता गोपबाली सदा रंगली चित्स्वरूपी मिळाली। करी रास क्रीडा सवे कृष्णनाथा। नमस्कार साष्टांग श्री साईनाथा। तुला मागतो मागणे एक द्यावे करा जोडितो दीन अत्यंत भावे। भवी मोहनी राज हातारी आता। नमस्कार साष्टांग श्री साईनाथा। ऐसा येई बासाई दिगंबरा अक्षय रूपावतारा सर्वहि व्यापक तू श्रुतिसारा। अनुसूया त्रिकुमारा बाबा येई बा। काशी स्नान जप प्रतिदिवशी कोल्हापुर भिक्षेसी निर्मल नदी तुंगा। जलप्राशी निद्रा माहुर देशी ऐसा येई बा। झोळी लोंबतसे वाम करी त्रिशूल डमरुधारी भक्ता वरद सदा सुखकारी। देशिल मुक्तिचारी ऐसा येई बा। पायी पादुका जपमाला कमंडलू मृगछाला धारण करशिबा। नागजटा मुकुट शोभतो माथा ऐसा येई बा। तत्पर तुझ्या जे ध्यानी अक्षय त्यांचे सदनी लक्ष्मी वास करी। दिनरजनी रक्षिसी संकट वारुणी ऐसा येई बा। या परिध्यान तुझे गुरुराया दृश्य करी नयनाया पूर्णानंद सुखे। ही काया लाविषी हरिगुण गाया ऐसा येई बा। साई दिगंबरा अक्षय रूपावतारा सर्वहि व्यापक तू श्रुतिसारा। अनुसूया त्रिकुमारा बाबा येई बा। सदासस्वरूपं चिदानन्दकन्दं जगत्सम्भवस्थान संहारहेतुं स्वभक्तेच्छया मानुषं दर्शयन्तं नमामीश्वरं सद्गुरुं साईनाथं। भवद्वान्तविध्वंसमार्तण्डमीड्यं मनोवागतीतं मुनिर्ध्यानगम्यं जगद्व्यापकं निर्मलं निर्गुणत्वां नमामीश्वरं सद्गुरुं साईनाथं। भवाम्भोधिमग्नार्दितानां जनानां स्वपादाश्रितानां स्वभक्तिप्रियाणां समुद्धारणार्थं कलौ सम्भवन्तं नमामीश्वरं सद्गुरुं साईनाथं। सदानिम्बवृक्षस्य मूलाधिवासात् सुधास्राविणं तीर्थमप्यप्रियन्तं तरुं कल्पवृक्षाधिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं। सदा कल्पवृक्षस्य तस्याधिमूले भवद्भावबुद्ध्या सपर्यादिसेवां ऋणां कुर्वतां भुक्तिमुक्तिप्रदन्तं नमामीश्वरं सद्गुरुं साईनाथं। अनेकाश्रुतातर्क्यलीलाविलासै समाविष्कृतेशान भास्वत्प्रभावम् अहं भावहीनं प्रसन्नात्मभावं नमामीश्वरं सद्गुरुं साईनाथं। सतां विश्रमाराममेवाभिरामं सदा सज्जनैः संस्तुतं सन्नमद्भिः जनामोददं भक्तभद्रप्रदन्तं नमामीश्वरं सद्गुरुं साईनाथम्। अजन्माद्यमेकं परब्रह्म साक्षात् स्वयं सम्भवं राममेवावतीर्णं भवद्दर्शनात् सम्पुनीता प्रभोऽहं नमामीश्वरं सद्गुरुं सायिनाथं। श्री साईश कृपानिधेऽखिल नृणां सर्वार्थसिद्धिप्रद युष्मत्पादरजप्रभावमतुलं धातापि वक्ता क्षमः सद्भक्त्या शरणं कृताञ्जलिपुट सम्प्रापितोऽस्मि प्रभो। श्रीमत्सायि परेश पादकमलान् नान्यच्छरण्यं मम सायि रूपधर राघवोत्तमं भक्तकामविबुधद्रुमं प्रभुं माययोपहत चित्तशुद्धये चिन्तयाम्यहमर्निशं मुदा। शरत्सुधांशु प्रतिमं प्रकाशं कृपातपत्रं तव सायिनाथ। त्वदीयपादाब्जसमाश्रितानां स्वच्छायया तापमपाकरोतु। उपासनादैवत सायिनाथ स्तवैर्मयोपासनिनास्तुतस्त्वं रमेन्मनोन्मे तव पादयुग्मे भृङ्गो यथाब्जे मकरन्दलुब्धः। अनेकजन्मार्जितपापसंशयो भवेद्भवत्पादसरोजदर्शनात्। क्षमस्व सर्वान् अपराधपुञ्जकान् प्रसीद साई सद्गुरो दयानिधे। श्री साईनाथ चरणामृतपूतचित्तास्तत्पादसेवनरतः सततं च भक्त्या संसारजन्यतुनितोर्धवनिर्गतास्ते कैवल्यधाम परमं समवाप्नुवन्ति। स्तोत्रमेतत् पठेद्भक्त्या यो नरस्तन्मना सदा सद्गुरु साईनाथस्य कृपापात्रं भवेद् ध्रुवम्। हरि ओम। यज्ञेन यज्ञमयजन्त देवा स्थानि धर्माणि प्रथमान्यासन्न तेहनाकं महिमान सजन्त यत्र पूर्वे साध्या सन्ति देवाः। ॐ राजाधिराजाय प्रसय्य सायिने नमो वयं वै श्रवणाय कुर्महे। समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातु। कुबेराय वै श्रवणाय महाराजाय नमः। ॐ स्वस्ति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्ठ्यं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्या ईशा सार्वभौमः सार्वाय शान्तादापरार्धात् पृथिव्यै समुद्रपर्यन्ताया एकराळिति तदप्येष श्लोको भिगीतो मरुतः परिवेष्टारो मरुतस्यावसङ्ग्रहे आवीक्षितस्य कामप्रियैर्विश्वे देवा सभासदैति। श्रीनारायण वासुदेवाय सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा अपराधं विहितमविहितं वा सर्वमेतत् क्षमस्व। जय जय करुणाब्धे श्री प्रभो साईनाथ। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। सद्गुरु साईनाथ।